ॐ श्रीमीनाक्षी पञ्चरत्नस्तोत्रम् उद्यद्भानुसहस्रकोटिसदृशाम् केयूरहारोज्ज्वलाम् बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिराम् पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् मुक्ताहारलसत्किरीटिरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् सिञ्जन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदां गिरिसुताम् वाणीरमासेविताम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलयाम् ह्रीङ्कारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभायानिकाम् श्रीमत्सन्मुखविघ्नराजजननी श्रीमज्जगन्मोहिनी मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानाप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणशानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकाम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम् नानायोगिमुनीन्द्रहृत्सुवसतिम् नानार्थसिद्धिप्रदाम् नानापुष्पविराजिताङ्घ्रियुगलाम् नारायणेनार्चिताम् नादब्रह्ममयी परात्परतराम् नानार्थतत्त्वात्मिकाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। ॐ श्रीमीनाक्षी पञ्चरत्नस्तोत्रम् उद्यद्भानुसहस्रकोटिसदृशाम् केयूरहारोज्ज्वलाम् बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिराम् पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् मुक्ताहारलसत्किरीटिरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् सिञ्जन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदां गिरिसुताम् वाणीरमासेविताम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलयाम् ह्रीङ्कारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभायानिकाम् श्रीमत्सन्मुखविघ्नराजजननी श्रीमज्जगन्मोहिनी मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानाप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणशानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकाम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम् नानायोगिमुनीन्द्रहृत्सुवसतिम् नानार्थसिद्धिप्रदाम् नानापुष्पविराजिताङ्घ्रियुगलाम् नारायणेनार्चिताम्
नाद ब्रह्ममयी परात्परतराम् नानार्थतत्त्वात्मिकाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। ॐ श्रीमीनाक्षी पञ्चरत्नस्तोत्रम् उद्यद्भानुसहस्रकोटिसदृशाम् केयूरहारोज्ज्वलाम् बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिराम् पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। मुक्ताहारलसत्किरीटिरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् सिञ्जन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदां गिरिसुताम् वाणीरमासेविताम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। श्रीविद्यां शिववामभागनिलयाम् ह्रीङ्कारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभायानिकाम् श्रीमत्सन्मुखविघ्नराजजननी श्रीमज्जगन्मोहिनी मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानाप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणशानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकाम्। मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम्। नानायोगिमुनीन्द्रहृत्सुवसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयी परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। ॐ श्रीमीनाक्षी पञ्चरत्नस्तोत्रम् उद्यद्भानुसहस्रकोटिसदृशाम् केयूरहारोज्ज्वलाम् बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिराम् पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। मुक्ताहारलसत्किरीटिरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् सिञ्जन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदां गिरिसुताम् वाणीरमासेविताम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। श्रीविद्यां शिववामभागनिलयाम् ह्रीङ्कारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभायानिकाम् श्रीमत्सन्मुखविघ्नराजजननी श्रीमज्जगन्मोहिनी मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानाप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणशानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकाम्। मीनाक्षी प्रणतोऽस्मि सन्ततमहम्
कारुण्यवारान्निधिम् नानायोगिमुनीन्द्रहृत्सुवसतिम् नानार्थसिद्धिप्रदाम् नानापुष्पविराजिताङ्घ्रियुगलाम् नारायणेनार्चिताम् नादब्रह्ममयी परात्परतराम् नानार्थतत्त्वात्मिकाम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम्। ॐ श्रीमीनाक्षी पञ्चरत्नस्तोत्रम् उद्यद्भानुसहस्रकोटिसदृशाम् केयूरहारोज्ज्वलाम् बिम्बोष्ठीं स्मितदन्तपङ्क्तिरुचिराम् पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम्। मुक्ताहारलसत्किरीटिरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् सिञ्जन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदाम् गिरिसुताम् वाणीरमासेविताम् मीनाक्षी प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम्। श्रीविद्यां शिववामभागनिलयाम् ह्रीङ्कारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभायानिकाम् श्रीमत्सन्मुखविघ्नराजजननी श्रीमज्जगन्मोहिनी मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानाप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणशानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकाम् मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिम्। नानायोगिमुनीन्द्रहृत्सुवसतिम् नानार्थसिद्धिप्रदाम् नानापुष्पविराजिताङ्घ्रियुगलाम् नारायणेनार्चिताम् नादब्रह्ममयी परात्परतराम् नानार्थतत्त्वात्मिकाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारान्निधिम्।